शुनकः अस्ति, शुनकः अस्ति, गृहम् अस्ति। शुनकः गृहस्य पुरतः अस्ति। शुनकः गृहस्य पुरतः अस्ति। बालकः अस्ति, गृहम् अस्ति। बालकः गृहस्य पुरतः अस्ति। पुस्तकं, पुस्तकम् अस्ति। शिक्षकः अस्ति। शिक्षकस्य पुरतः पुस्तकम् अस्ति। शिक्षकस्य पुरतः पुस्तकम् अस्ति। द्वारम् अस्ति। मम पुरतः द्वारम् अस्ति। मंजूषा, कपाटिका, मंजूषा अस्ति। मम पुरतः मंजूषा अस्ति। पुरतः, वाक्यं पुरतः। गृहस्य पुरतः मार्जालः अस्ति। उत्तमम्, उत्तमम्। विद्यालयस्य पुरतः छात्रा अस्ति। उत्तमम्। दूरवाणी कुत्र अस्ति? दूरवाणी कुत्र अस्ति? मम पुरतः दूरवाणीम् अस्ति। किरणः अस्ति। किरणः कुत्र अस्ति? मम पुरतः किरणः अस्ति। उत्तमं, किरणः अस्ति, समीचीनं। सङ्गणकम् अस्ति। सङ्गणकं कुत्र अस्ति? मम पुरतः सङ्गणकम् अस्ति। दूरवाणी अस्ति, कुत्र अस्ति? मम पुरतः दूरवाणीम् अस्ति। उत्तमम्, उत्तमं। मम पुरतः द्वारम् अस्ति। मम पुरतः द्वारम् अस्ति। मम पृष्ठतः, पृष्ठतः भित्तिः अस्ति। भित्तिः। मम पृष्ठतः भित्तिः अस्ति। भावचित्रम् अस्ति। भावचित्रम् अस्ति। मम पृष्ठतः भावचित्रम् अस्ति। मम पृष्ठतः भावचित्रम् अस्ति। पुस्तकम् अस्ति। पुस्तकं कुत्र अस्ति? शिक्षकः अस्ति, पुस्तकं। शिक्षकस्य पृष्ठतः पुस्तकम् अस्ति। उत्तमम्। आसन्दः अस्ति। कुत्र अस्ति? शिक्षकः। शिक्षकस्य पृष्ठतः आसन्दः अस्ति। उत्तमं। वाक्यं पृष्ठतः। मम पृष्ठतः द्वारम् अस्ति। उत्तमम्। विद्यालयस्य पृष्ठतः काननम् अस्ति। उत्तमम्, उत्तमम्। गृहस्य पृष्ठतः नदी अस्ति। उत्तमम्, उत्तमम्। पुरतः, पृष्ठतः। वदतु। पुरतः, पुरतः पृष्ठतः। उत्तमं। पुनः। पुरतः पृष्ठतः। उत्तमम्। रामः अस्ति, लक्ष्मणः अस्ति, सीता अस्ति। लक्ष्मणस्य वामतः, लक्ष्मणस्य वामतः रामः अस्ति। रामस्य वामतः सीता अस्ति। लक्ष्मणस्य वामतः रामः अस्ति। रामस्य वामतः सीता अस्ति। मम वामतः घटी अस्ति। घटी अस्ति। मम वामतः करवस्त्रम् अस्ति। वामतः, वाक्यं वामतः। मम वामतः दर्पणम् अस्ति। दर्पणः अस्ति। मम वामतः दर्पणः अस्ति। उत्तमम्। गृहस्य वामतः मार्जालः अस्ति। उत्तमम्। विद्यालयस्य वामतः छात्रा अस्ति। उत्तमम्। वातायनं, विंडो, वातायनं। हाँ,
मम वामतः वातायनम् अस्ति। उत्तमं। स्यूतः। मम वामतः स्यूतः अस्ति। उत्तमं। मम पुरतः द्वारम् अस्ति। मम पृष्ठतः भित्तिः अस्ति। मम वामतः पुस्तकम् अस्ति। मम दक्षिणतः आसन्दः अस्ति। दक्षिणतः। सीतायाः दक्षिणतः रामः अस्ति। रामस्य दक्षिणतः लक्ष्मणः अस्ति। दक्षिणतः। मम दक्षिणतः आसन्दः अस्ति। मम दक्षिणतः शय्या अस्ति। वाक्यं दक्षिणतः। मम दक्षिणतः चषकः अस्ति। उत्तमं। मम दक्षिणतः मार्जालः अस्ति। उत्तमं। मम दक्षिणतः किमपि नास्ति। किमपि नास्ति। उत्तमं। स्यूतः कुत्र अस्ति? स्यूतः मम पुरतः अस्ति। उत्तमम्। आसन्दः कुत्र अस्ति? आसन्दः मम पृष्ठतः अस्ति। उत्तमं। वातायनं कुत्र अस्ति? वातायनं मम वामयतः अस्ति। वामतः अस्ति। वामतः अस्ति। उत्तमं। मार्जालः कुत्र अस्ति? मार्जालः दक्षिणतः अस्ति। उत्तमम्। उत्तमं। पुरतः, पृष्ठतः, वामतः, दक्षिणतः। वदतु। पुरतः, पुरतः, पृष्ठतः, वामतः, दक्षिणतः। पुनः पुरतः, पृष्ठतः, वामतः, दक्षिणतः। उत्तमम्। गृहम् अस्ति। किं किम् अस्ति वदतु। गृहस्य वामतः पुष्पम् अस्ति। गृहस्य दक्षिणतः कारयानम् अस्ति। वदतु वाक्यम्। गृहस्य दक्षिणतः कारयानम् अस्ति। गृहस्य पृष्ठतः वृक्षम् अस्ति। वृक्षः अस्ति। गृहस्य पृष्ठतः वृक्षः अस्ति। गृहस्य वामतः पुष्पम् अस्ति। गृहस्य वामतः नदी अस्ति। उत्तमं। सेतुः। गृहस्य वामतः सेतुः अस्ति। उत्तमम्। उत्तमं। समीचीनं। गुड्।